श्रीगुरुभ्यो नमः। वन्दे वेदान्तदेशिकम्। श्रीगरुडदण्डकस्य चतुर्थश्लोकः। आदौ श्लोकानुसन्धानम्। नम इदमजहत्सपर्याय पर्याय निर्यातपक्षानिलास्पालनोद्वेलवातोऽधिवीची चपेटाहतागाधपागाळभागार संक्रुद्ध नागेन्द्र पीडाश्रिणी भावभास्वन्नखश्रेणये चण्डतुण्डाय नृत्यद्भुजङ्गभ्रुवे वज्रिणे दंष्ट्रया तुभ्यमध्यात्मविद्या विधेया विधेया भवदास्यमापादयेथादयेथाश्च मे। श्रीवेदान्तदेशिकविरचित श्रीगरुडदण्डकस्य चतुर्थखण्डः अयम् सम्पूर्णदण्डकस्य अत्यन्तं भीकरः शब्दालङ्कारदृष्ट्या अत्यद्भुतः नितान्तं रुचिरः तेजोमयः भागः इति मन्यते। अत्र गरुडस्य उड्डयनेन समुद्रेषु पातालेषु च जायमानः भौतिकप्रभावः वर्णितः। पदविभागः अन्वयक्रमे इत्थं वर्तते। इदमजहत्सपर्याय पर्याय निर्यात पक्षानिलास्फालनोद्वेलपातोदिवीचीचपेटाहतागाधपातालभाङ्कार संक्रुद्धनागेन्द्रपीडाशुनीभावभास्वन्नखश्रेणये इति एकं समस्तं पदं। चण्डतुण्डाय नृत्यद्भुजङ्गभ्रुवे वज्रिणे नमः। दंष्ट्रया तुभ्यम् अध्यात्मविद्या विधेया विधेया भवद्दास्यम् आपादयेथाः दयेथाश्च मे। प्रतिपदार्थस्तावत् नम इति नमामि इत्यर्थः। तस्मै नमः इति वक्तव्यम्। अर्थात् नमःशब्दयोगे चतुर्थ्याभाव्य अतः अन्यानि पदानि यानि च नमःशब्देन अन्वयं प्राप्नुवन्ति तानि सर्वाण्यपि चतुर्थी विभक्त्यां वर्तन्ते इति अवधेयमत्र। इदमजहत्सपर्याय इति द्वितीयं पदम्। इदम् अजहत्सपर्याय, इदम् अजहत्सपर्यः, सपर्यः इति मूलं पदं। तत्र सपर्या नाम सेवा यस्मिन् न जहन्ति तत् इत्यत्र भावः। अर्थात् अयं सर्वकाल सर्वदेश सर्वावस्थासु पूज्यः तस्मै नमः इति अर्थः। पर्याय निर्यात इत्यारभ्यमाणे पदे पदविभाग इत्थं वर्तते। पर्याय निर्यात पक्ष अनिल आस्फालन उद्वेल पाथोदि वीची चपेट आहत अगाध पाताल भाङ्कार संक्रुद्ध नागेन्द्र पीडा असृणीभाव भास्वत् नखश्रेणये। अत्र अनेकपदसङ्गुष्टमिदं पदं चेदपि अत्र समुपस्थितपदार्थानां पदानाम् अर्थावगमनेन देशिकवर्याणां कल्पनाशक्तिः भाषायां तेषां पारङ्गतिश्च अवगम्यते। पर्याय निर्यात पक्षानिल आस्फालन। पर्याय अर्थात् पर्यायेण पुनः पुनः, आस्फालनं नाम विक्षेपणं, निर्यात समुत्पन्न, विक्षेपणेन एवं समुत्पन्न, पक्ष अनिल पक्षाभ्यां जायमानेन अनिलेन वायुना। फ्लापिङ्ग् द विङ्ग्स् इत्यस्मिन् अर्थे पक्षास्फालनमिति पदमत्र प्रयुक्तं वर्तते। गरुडस्य पङ्खविक्षेपेण पक्षास्फालनेन जायमानेन प्रचण्डवायुना इति फलितार्थः। एवञ्च अग्रे उद्वेलन पाथोदि वीचीचपेटः। उद्वेलन उद्वेलितः उत्तेजितः, पाथोदिः समुद्रः तस्य, वीची वीची नाम ऊर्मयः, चपेट करतलप्रहारः चपेटशब्देन उच्यते। अर्थात् पूर्वोक्तपक्षास्फालनेन जायमान प्रचण्डवायुना उत्तेजितः समुद्रः तस्मिन् जायमान ऊर्मिभिः चपेटाप्रहारः क्रियते स्म इति अत्र ऊहा। आहत अगाध पाताल भाङ्कार। एवंभूत ऊर्मि चपेटप्रहारेण समुद्रान्तर्गत पाताललोकेषु प्रतिध्वनिः श्रूयते स्म। तदेव अत्र अग्रे कथ्यते। आहतः ऊर्मीचपेटैः अनुविद्धः, अगाधः अतिगभीरः अतलस्पर्शः, पाताल अधोलोकः तेषु जायमानः, भाङ्कार अत्र ध्वन्यनुकरणं भाम् इति शब्दः जायते इति
प्रकटयितुं भाङ्कारशब्दस्य प्रयोगः। संक्रुद्धनागेन्द्र पीडासृणीभाव। संक्रुद्धः अनेन शब्देन प्रकोपितः संक्रुद्धः नागेन्द्रः नाम नागः पातालेषु सर्पाणां वासः इति सर्वैः ज्ञायते। तेषां नागाणां पीडा बाधा जायते। असृणीभाव। सृणीभाव नाम नियन्त्रणे अवस्थानं तद्विपरीतमत्र। भास्वत् नखश्रेणे भास्वत् प्रकाशमानः नखश्रेणये कुराणां पङ्क्तिः यस्य तस्मै अर्थात् संक्रुद्धनागाणां दमनाय समर्थाः अंकुशवत् प्रकाशमानाः नखाः यस्य तस्मै। चण्डतुण्डाय चण्डः भीकरः तुण्डः चुञ्चु यस्य तस्मै चण्डतुण्डाय। नृत्यद्भुजङ्गभ्रुवे नृत्यत् नृत्यन्तौ भुजङ्गौ पन्नगौ भ्रुवे चतुर्थन्तं पदमिदं अतः भ्रुविक्षपः यस्य तस्मै अर्थात् नृत्यन्तौ भीकरविषानागौ एव तत्र भ्रुकुटिविन्यासः। तत्तादृश भयानक प्रचण्डरूप गरुडस्य अस्माभिरत्र ऊह्यम्। अत एव अयं श्लोकः दण्डकेऽस्मिन् अत्यन्तं गरुडस्य विकटकराल रौद्ररूपं प्रदर्शयति इति यथा पूर्वमुक्तं तत्सत्यमिति भाति। दंष्ट्रया साधारणतया तीक्ष्णदन्ताः दंष्ट्रशब्देन बोध्याः, किन्तु अत्र पक्षिविशेषस्य प्रसङ्गे इदं तस्य चञ्चूमेव निर्दिशति इति मन्तव्यम्। वज्रिणे वज्रं लोकस्य विद्यमान सकलेषु पदार्थेषु कठोरः द्रव्यविशेषः। अतः गरुडस्य दंष्ट्र चुञ्चू एव तथा वज्रवत् दृढः इत्यर्थे वज्रिणे। देहदार्ढ्येन दंष्ट्रबलेन च सर्वमहाबलशालिन् इत्यस्मिन् अर्थे। तस्मै तुभ्यम् अध्यात्मविद्या विधेया विधेय। गरुडः वेदस्वरूपः, अतः तदङ्गभूतः वेदान्तस्य विधेया वेदान्तस्य पठनं विधेया नाम ज्ञातव्या, तस्मात् ज्ञातव्यमिति। विधेया इति इतोपि द्वितीयवारं विधेयशब्दस्य प्रयोगः। विधेया नाम विनयग्राहिन् आज्ञाकारी इत्यर्थः। अत्र द्वितीयविधेयशब्देन अहं तव विधेयः तव छन्दानुवर्ती भवेयं तथा क्रियतामिति प्रार्थयति। मे मयि मन्मनसि भवद्दास्यमापादयेताः भवत् दास्यम् आपादयेताः तव दास्यत्वं मयि भवतु तथा कुरु इत्यर्थः। दयेथाः अपि च मयि दयां कुरु इति अस्य प्रतिपदार्थः। अस्मिन् श्लोके विशेषांशाः केचन सन्ति। एकस्तावत् भाङ्कार इति ध्वन्यानुकरणरूपं पदमिदं देशिकवर्येण श्रीरघुवीरगद्येऽपि टङ्कृति इति प्रभोः श्रीरामकोदण्डस्य ज्याप्रयोगेन स्यायमान ध्वन्यनुकरणरूपं पदमेकं प्रयुक्तं टङ्कृतिरिति। तत्र पङ्क्तिस्तु कटरटतरणिनि ठङ्कृति चटुलकठोरकार्मुक इति। द्वितीयविशेषस्तु विधेया विधेया इति समानपदं द्विवारं प्रयुक्तं, तथापि उभयोः पदयोः भिन्नार्थकत्वात् नास्ति द्विरुक्तिः। तृतीयविशेषस्तु पातालवासिनां क्रूरनागानां दमने गरुडस्य खुराः एव अंकुशायन्ते इति सुन्दरप्रयोगः अयमपि। अग्रिमश्लोकः अग्रिमे भागे चर्च्यते। निगमान्तमहादेशिकाय नमः। नमैदमजहत्सपर्याय पर्याय निर्यातपक्षानिलास्पालनोद्वेलपाथोऽधिवीची चपेटाहता गाधपागाळभाङ्कार संक्रुद्ध नागेन्द्र पीडाश्रिणी भावभास्वन्नखश्रेणये चण्डतुण्डाय नृत्यद्भुजङ्गभ्रुवे वज्रिणे दंष्ट्रया तुभ्यमध्यात्मविद्या विधेया विधेया भवदास्यमापादये